मशकपीडानिवारकं तायकम् कस्यचित् कार्यस्य निमित्तं कोदण्डः नगरं गतवान्। राजमार्गस्य पार्श्वे वृक्षस्य अधः जनानां सम्मर्दः तेन दृष्टः। सः कुतूहलेन जनसमूहसमीपं गतवान्। तत्र तेन वृक्षस्य अधः व्याघ्रचर्मणः उपरि उपविष्टः दीर्घश्मश्रुधारी कश्चन सन्न्यासी दृष्टः। सः ललाटे कुङ्कुमं धृत्वा कण्ठे फूलरुद्राक्षमालां धृतवान् आसीत्। समूहस्थाः जनाः परस्परं वदन्ति स्म, एषः मन्त्रवेत्ता एकम् अपूर्वं तायकं ददाति। तद्बलात् सर्वविधसमस्याः अपि परिहृताः भवन्ति। दिनद्वयतः एषः अत्र अस्ति। विन्ध्याचले स्थितस्य जीर्णमन्दिरस्य उद्धारार्थम् एव सः 5 रूप्यकैः तायकस्य विक्रयणं कुर्वन् अस्ति इति। कोदण्डः गृहस्य पृष्ठभागे एकं कूपं खनितवान् आसीत्। महान् व्ययः कृतः आसीत् तेन, तथापि जलं तु न प्राप्तम् एव। एतां समस्यां एषः सिद्धपुरुषः परिहरेत् अपि इति विचिन्त्य सः सन्न्यासिनः समीपं गतवान्। तावता वेगेन आगतः कश्चन वृद्धः जनान् निवारयन् सन्न्यासिनः समीपम् आगत्य, भवता तायकं दत्त्वा उक्तम् आसीत् यत् एतत् प्रकोष्ठे स्थापितं चेत् मशकबाधा न भविष्यति एव इति। ह्यः रात्रौ मया तथैव कृतम्, किन्तु प्रकोष्ठे मशकानाम् एव साम्राज्यम् आसीत्। क्षणमात्रम् अपि मया निद्रा न प्राप्ता। भवतः तायकः निष्प्रयोजकः संवृत्तः इति। तदा सन्न्यासी शान्तस्वरेण अवदत्, मया यथा उक्तं तथा न कृतं भवता। मशकजालस्य अन्तः तत् स्थापयित्वा भवता शयनं कृतं यदि स्यात्, तर्हि ये कोऽपि मशकः भवन्तं न अपीडयिष्यत् इति।